नमस्ते रुद्रमन्यमभूतोऽथ निशमे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यात ईशुस्तिवतमाधिवं बभूव ते तनुः शिवाशरव्याय तवतया नो रुद्रं मृडय याते रुद्रशिवा तनूरघोर अपापकाशिनी तया नस्तनुभाषन्तवया गिर्सन्ताभिजागशीः यामिषं गिच्छन्तहस्ते बिभर्षस्तवे शिवां गिरित्रतं गुरुमाहि पुंसि श्रीमेन वचसा त्वा गिरिसाक्षावदामसि यथा नः सर्वमिज्जन्त यक्ष्मं सुमना असत् अभ्यवोचदधि प्रत्मो दैव्योऽभिषक् अहीगुस्य सन्वां जम्बयत्सन्वा आश्चयातु धान्यः असौ यस्त्राम्रो अरुणमुत बभ्रुस्सु मङ्गलः ये क्षेमागुं रुद्रा अभितो दिक्षु श्रुता सकस्रतो वैश्गुङ्गीड ईमहे असभ्योपतिनीलग्रीवो विलोकितः उदैनं गोप अदुसन्नुदघार्यः उदैनं विश्वाभूतानि सदुष्टो मुडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय नीलकृते असव्यो हस्ते तेभ्यो करं नमः क्रमुञ्च तन्वनस्पमुयोरार्तियोर्ज्या यास्ते हस्तकिस्पत्ता भगवो वप आस्तत्यधनुस्वगुं सहस्राच सदेषु ते निशीर्य शल्यानाकाशिवो नः सुमना भव विज्जं धनुःकपर्दिनो विशल्यो मानवागुम्भुजा अनेसन्नस्येष महापुरस्य निषङ्गरिः या ते हेतिर्मीडुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अश्वायुधाय तथा दुग्धने उपाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अतो विसुतिस्तवारे अस्मिन्निदेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। बोलो हर हर महादेव। For more videos, subscribe to BCN channel. గంట మర్చిపోకండి, కొట్టేసేయండి. Please subscribe BCN ఛానల్. ప్లీజ్ సబ్స్క్రైబ్ BCN ఛానల్. ఇందులో మీకు కావాల్సిన అన్ని రకాల హంగులు ఉంటాయి. Hi, this is MM Sri Lanka. Please subscribe to BCN channel.